वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। हस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्रागुः वार्तिकज्ञामनीषिणः। तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः ऋतया शिवसूत्राणि आदेशा आगमस्तथा प्रत्यया शिवसूत्राणि आदेश आगमास्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। धातुपाठो गणपाठः उपदेशाः प्रकीर्तिताः अथ तृतीयोऽध्यायः द्वितीयः पादः। अथ तृतीयोऽध्यायः तृतीयः पादः प्रत्येकं सूत्रस्य द्विवारं पठनं कुर्मः। कर्मणि कर्मण्यन् कर्मण्यन् पुनः एकवारं टू टाइम्स। कर्मण्यन् ह्वावामश्च वावामश्च वावामश्च आतोनुपसर्गकः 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 सुपिस्थः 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 तुन्दशोकयोः परिमृजापनदोः तुन्दशोकयोः परिभृजापुनदोः परिमृजापनुदोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः प्रेदाज्ञः
प्रेदार्यः समिख्यः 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 गापोष्ठक गापोष्टक गापोष्टक अरतेरनुद्यमनेच हरतेरनुद्यमनेच् करतेरनुद्यमनेच् वयसि च वयसि च आङिताच्छील्ये आनीताच्छिल्ये आनीताच्छिल्ये अर्हः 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 स्तम्भकर्णयोरमिजपोः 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 शमिधातोः संज्ञायाम् शमिधातोः संज्ञायाम् शमिधातोः संज्ञायाम् अधिकरणे शेतेः अधिकरणे शेतेः अधिकरणे शेतेः चरेष्ठः चरेष्टः चरेष्टः भिक्षासेनादायेषु च भिक्षासेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि पूर्वे कर्तरि पूर्वे कर्तरि कृञो हेतु ताचील्यानुलोम्येषु ज्ञो हेतुताचिल्यानुलोम्येषु ज्ञो हेतुताचिल्यानुलोम्येषु दिवा विभा निशा प्रभा भास्करान्तानन्तादि भगुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जंघा बाह्वहर्यत्तद् हर्यत्तद्धनु तद्धनु ऋषु दिवा विभानिशा प्रभा भास्करान्तानन्तादि बहुनादि किं लिपि लिपि बलि भक्ति कृतचित्र क्षेत्र संख्या जंघा बाहो हर्यतनुर ऋषु बाह्वहर्यत्तद्धनुर तद्धनुर ऋषु बाह्वहर्यत्तद्धनु तद्धनुः उहुषु हर्यतद्धनुरुषु तद्धनुर तद्धनुरऋषु तद्धनुरषु तद्धनुर दिवा तद्धनुर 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 तद्धनुरषु तद्धनुरऋषु तद्धनुरषु दिवा पुनः एक बार विभानिशा प्रभा भास्करान्तानन्तादि बाहुनादि किं लिपि लिपि बलि भक्ति कर्तचित्र क्षेत्र संख्या जंघा बाह्व धनुरषु धनुरषु तद्धनुरऋषु तद्धनुरऋषु तद्धनुरषु ऋषु कर्मणि भृतौ कर्मणि भृतौ दशब्दश्लोककलगगाथा वैरचाटुसूत्रमन्त्रपदेषु न शब्दश्लोक गाथा वैरचाटुसूत्रमन्त्रपदेषु न शब्दश्लोक कमलनाथ वैरचाटुसूत्रमन्त्रपदेषु स्तम्भशकृतोरिन् स्तम्भशकृतोरुन् हरतेर्धृतिनाथयोः पशौ हरतेर्दितिनाथयोः पशौ हरतेर्दितिनाथयोः पशौ
सत्यापपाशरूपवीडातुल श्लोकसेना लोमत्वचवर्म वर्णचूर्ण चुरादिभ्यो निच सत्यापपाशरूप वीणातूलश्लोकसेना लोम त्वचवर्मवर्णचूर्णचूरादिभ्यो निच अचोन् इति अचोन् इति अत उपधायाः अदोपधायाः निचश्च निचश्च हेतुमति च हेतुमति च हर्ति ह्रीव्लीरीक्ष्णो यीक्ष्मा यात्तां पुङ्नौ अर्तिह्रीक्ष्णुयीक्ष्मायातां पुङ्नौ चुरादिभ्यः धातुभ्यः निच् प्रत्ययः भवति। निच् प्रत्ययः कीदृशः प्रत्ययः? निच् प्रत्ययस्य विशेषाः के आर्धधातुक प्रत्ययः। अनन्तरं कृत् प्रत्ययः अर्धधातुका कृत् वा न वा? अकृत् अकृत् कृदतिङ् इति सूत्रं तत्तु धातोः इति अधिकारे वर्तते 3191 तत्र एतत् सूत्रं पूर्वम् अस्ति एकनवतितम सूत्रात् पूर्वं तृतीय अध्याये प्रथमपादे ये प्रत्ययाः उच्यन्ते ते सर्वे अकृत् प्रत्ययाः एव। धातोः इति अधिकारे एव 3191 तत्र एव कृदतिङ् इति सूत्रं वर्तते। अतः निष्प्रत्ययः अकृत् प्रत्ययः न तु कृत्। कृत् भवति वा? कथं भवति? न भवति किल। चुरादिभ्यः निच् इति सूत्रं 3125 कृदतिङ् 3193। अतः धातुः प्रत्ययः आर्धधातुक प्रत्ययः न तु कृत्। अन्यत् विशेषणमस्ति वा? किमपि अन्यत् विशेषणं? नित् प्रत्ययः नित् भवति। नित्वात् किं भवति? वृद्धिरादेश अचोन् इति सूत्रेण वृद्धिः। अचः इति अजन्तस्य अङ्गस्य इत्युक्ते इकः एव अङ्गस्य निति प्रत्यये धातुः नित् प्रत्ययः नित् प्रत्ययः निश्। अतः वृद्धि अङ्गकार्यं भवति। अथवा यदि उपदा वर्णः अकारः तर्हि अन्त्यवर्णः न तु अच् किन्तु उपदा वर्णः ह्रस्वकारः तर्हि वृद्धिः भवति। यथा पट् फाट् भवति फाटी किल। अतो उपदायाः वृद्धिः। यदि अन्त्यवर्णः न तु इक् उपदा अपि न तु ह्रस्वकारः किन्तु ह्रस्व इक् वर्णः अस्ति तर्हि ह्रस्वपदा इकः ह्रस्व इक् उपदायाः गुणादेशः भवति। केन सूत्रेण?
केन अतः सूत्रेण सार्वधातुक आर्धधातुकयोः वदतु वदतु yes 7384 एतत् अतिमुख्यसूत्रं कदापि न विस्मर्तव्यम् सार्वधातुक अर्धधातुकयोः पुगन्तलघुपदस्य च 7386 yes ओके प्रत्ययेन प्रत्ययं योजयित्वा धातोः किं भवति किं सिद्ध्यति शप् प्रत्यय न न न निच् प्रत्ययः धातोः परः निच् प्रत्ययः भवति निच् प्रत्ययं योजयित्वा धातोः किं भवति किं प्राप्नोति नूनधातु नूतनधातुः सनाद्यन्तः धातः इति सूत्रेण आतिदेशिक धातवः सिद्ध्यति आतिदेशिक धातूनां रूपाणि कस्य गण धातुवत् भवन्ति भवादिगणे एव गणान्तर्भूताः इति मत्वा सार्वधातुकप्रत्यये परे शप् भवति किल अतः चुरादिगण धातुभ्यः निच् प्रत्ययं प्रथमं कृत्वा अनन्तरं शप् प्रत्ययः भवति इति नियमः अस्ति अवगम्यते किन्तु सर्वेभ्यः चुरादिगण धातुभ्यः निच् न भवति चुरादिगणे केचित् धातवः सन्ति तेभ्यः विकल्पेन निच् भवति केचन धातवः सन्ति तेभ्यः निच् न भवति सार्वधातुकप्रत्यये परे शप् एव भवति अद्य तस्मिन् विषये विस्तारेण पश्यामः अतः सावधानतया श्रवणं कर्तव्यम् ओके रैट् भवतु निचश्च इति सूत्रमपि दृष्टं निचश्च इति सूत्रेण किम् उच्यते धातोः निच् प्रत्ययं योजयित्वा नूतनधातुः आतिदेशिकधातुः सिद्ध्यति भवतु इदानीं धातुः एषः धातुः परस्मैपदी वा आत्मनेपदी वा उभयपदी निजन्तधातवः तत्रापि निजन्तधातवः प्रायेण उभयपदिनः भवन्ति किन्तु तत्रापि केचित् नियमाः सन्ति तत्र केचन धातु केभ्यश्चन धातुभ्यः परस्मैपदप्रत्ययाः एव भवन्ति तद्वत् आत्मनेपदप्रत्ययाः इति नियमाः सन्ति तद्विषये अपि पश्यामः अनन्तरम् अन्यविषयमपि वदतु चुरादिभ्यः यः प्रत्ययः निच् प्रत्ययः भवति कस्मिन् अर्थे भवति कस्मिन् अर्थे प्रयुज्यते निच् चुरादिभ्यः धातुभ्यः स्वार्थे स्वार्थे निच् प्रेरणार्थे अपि भवति अतः धातोः अतः संदर्भं दृष्ट्वा प्रसंगं दृष्ट्वा एव वक्तुं शक्यते स्वार्थे प्रत्ययः भवति वा प्रेरणार्थे भवति वा किन्तु सामान्येन चुरादिभ्यः स्वार्थे निच् प्रत्ययः भवति हेतुमति च इति सूत्रेण सर्वेभ्यः धातुभ्यः इत्युक्ते चुरादिगण धातुभ्यश्च सर्वेभ्यः धातुभ्यः प्रेरणार्थे निच् भवति
प्रेरणार्थे निच् कॉसेटिव प्रयोजककर्ता कॉसेटिव एजेंट तत्प्रयोजको हेतुश्च हेतुमति च किल अवगम्यते यस् इदानीं तदेव अस्माभिः गतवर्गे दृष्टम् एतदपि दृष्टं किन्तु अस्य सूत्रस्य विषये विस्तारेण अनन्तरं पश्यामः इदानीं भवतु इदानीम् अत्र पश्यतु कृपया पश्यतु नित्य निजन्ताः चुरादयः अत्र पश्यतु चुरादिगण धातूनां विभागः एतावत् कृताः नित्य निजन्ताः इति नित्य निजन्ताः वा निजन्ताः वैकल्पिक निजन्ताः अपि अस्ति वैकल्पिक निजन्ताः इत्युक्ते निच् प्रत्ययः विकल्पेन भवति वा निजन्ताः प्रथमं नित्य निजन्ताः चुरादयः अत्र के धातवः सन्ति इति पश्यामः धातूनां विभागः यथा पूर्वम् अस्माभिः कृतः तद्वत्येव अत्रापि अजन्त धातवः अतुपद इतुपद ऋतुपद उत्तुपद इति निजन्त नित्य निजन्त चुरादि गण धातवः एते धातवः अत्र धातूनाम् आवलीं द्रष्टुं शक्यते एते एव एतेभ्यः धातुभ्यः निच् प्रत्ययः नित्यं भवति ज्ञा धातु अस्ति ज्ञा धातोः निच् भवति एव चुरादिगण धातुभ्यः ज्ञा धातोः निच् भवति तेन ज्ञापयति पुक्कावं कृत्वा ज्ञापि ज्ञापे ज्ञापे ज्ञापयति निचश्च इति सूत्रेण तत्र विप्राय क्रियापले आत्मनेपदी परगामी क्रियापले शेषात् कर्तरि परस्मैपदम् इति सूत्रेण परस्मैपदी अपि भवति अतः ज्ञापयति ज्ञापयते इति रूपम् तद्वत् एते कति धातवः सन्ति नित्य अजन्त नित्य निजन्ताः चत्वारः धातवः तद्वत् ह्रस्व अत् उपदा धातवः बहवः धातवः सन्ति पश्यामः तद्वत् अनेके धातवः सन्ति यदि समयः मिलति तर्हि सर्वेषां धातूनां रूपमपि पश्यामः इदानीं तड् धातु अस्ति तड् इत्युक्ते ताडने आघाते बीटिंग मम इष्ट धातवः ओके ताडने इदानीं वाचस्पति तड् धातोः रूपं वदतु निष्प्रत्ययं योजयित्वा निच् प्रत्ययस्य योजनेन किं रूपम् तड् प्लस निच् नित्वात् नित् प्रत्यये परे अत उपदायाः वृद्धिः नकारस्य प्रत्ययस्य आदिः चुटु इति सूत्रेण यत् अलन्त्यम् अपि यत् चकारस्यापि अतः इ ताड् प्लस इ ताडे ताडि इति आतिदेशिक धातुः नूतन धातुः कर्तरि सार्वधातुके प्रत्यये परे गणविकरण प्रत्यय भवति शप् कीदृशः प्रत्ययः सार्वधातुक तेन अङ्गकार्यं भवति वा भवति ताडे केन सूत्रेण सार्वधातुक आर्धधातुकयोः कमान् ताडे अनन्तरं सन्धिकार्यं कृत्वा ताडै प्लस अ ताडय
इदानीं नूतन धातुः लभ्यते, एतावत् नूतन धातुः लभ्यते, तस्य रूपम् इदानीं वदतु। लट् रूपं किम्? ताडयति, ताडयतः, ताडयन्ति, ताडयसि, ताडयतः, ताडयतः, ताडयामि, ताडयाम, ताडयावः, ताडयाम। एषः धातुः परस्मैपदी वा आत्मनेपदी वा? उभयपदी। उभयपदी। उभयपदी, yeah. उभयपदी। ताडयति कदा भवति? शेषात् कर्तरि परस्मैपदम् इति सूत्रेण परगामी क्रियापले परस्मैपद प्रत्ययः भवति। कर्तृगामिनी क्रियापले स्वरितङ्गितः कर्तव्यप्राये क्रियापले निचश्च इति सूत्रेण निचश्च आत्मनेपद प्रत्ययः भवति परगामी क्रियापले, यस्। किल? तद्वत् एव लड् धातोः अपि। रमा वदतु। लाडयति, लाडयते। लाडय कथं भवति इति जानीमः। लड् प्लस् निच्, लड् प्लस् निच् लाडि। कथं लाडि भवति? केन सूत्रेण? उपधादीर्घत्वं। सनादिन्ता धातवः नूतन धातु। कथं लड् बिकम् लाड् भवति? अतोपदायाः तेन लाडि। अनन्तरं शप् योजयित्वा लाडि, लाडे, लाडि, लाडय। लाडय इति रूपं घन विकर्ण सहित रूपं, धातोः रूपं लाडय। लाडय इति न तु धातुः, लाडि एव धातुः। घनविकरणं योजयित्वा लाडय इति। आतिदेशिक धातुः तु लाडि एव, ताडि एव, काडि एव, श्वाटि एव। घनविकरण प्रत्ययः यः प्रत्ययः धातोः भवति बादिगणे, बादिगण धातुभ्यः शप् प्रत्ययः, शप् प्रत्ययं योजयित्वा रूपं लाडय इति भवति, किल? भवतु। खन निमीलने वाचस्पति रूपं कानय, कानय। लट् रूपम् अथवा लोट् रूपं किमपि भवतु, वदतु। कानयति, कानयति, कानयते। श्रण राम। श्राणय, हम्म श्राणय, श्राणयति, श्राणयते। राम, सॉरी, वाचस्पति यत्। यातय, हम्म यातयति, यातयते। प्रथ, राम। प्रार्थयति, प्रार्थय, प्रार्थय, प्रार्थयति, प्रार्थयते। प्रार्थयते। श्रथ वाचस्पति। प्रार्थयति, प्रार्थयते। राम, बद। बाधय, बाधयति, बाधयते। क्लप वाचस्पति। हल्पय, वदतु। हल्पय, हौपय। हल्पय। कथं हौपय? अकारः अस्ति, लकारः अकारः अस्ति। क्लाप्, क्लापि, क्लापे, क्लापय। अतोपदायाः एव, अतोपदायाः वृद्धिः।
Vyanjanam, not swara. not Vya. swara. Okay. Okay. Klapayati. Kla. Rama. Amaya, Hmm. amayati, amayate. आमी धातोः लङ् रूपं वदतु रमा. लङ् रूपं परस्मैपदे आत्मनेपदे वा? परस्मैपदी. आम आमय आमयत् आमयत् आमयताम् आमयन् आमयः आमयतम् आमयत आमयम् आमयाव आमया आमयाव. आमयाव. वाचस्पति. चर धातोः रूपं. Charaya. चारि चारे चारय. चारयति. Charayati. चारयति. कल. राम. कालय कालयति कालयते. वाचस्पति. चल. Chalaya. Chalayati. Chalayate. तल प्रतिष्ठायाम्. राम. तालय तालयति तालयते. जल अपवारणे. राम. वाचस्पति. Chalaya. Jalayati. Jalayate. क्षल. रक्षा शौचकर्मणि टू क्लीन. प्रक्षालयति क्षालयति. राम. क्षालय क्षालयति क्षालयते. पश बंधने. वाचस्पति. Pashaya. Pashayati. Pashayate. लस धातु. राम. राम. लासय लासयति लासयते. तरस धारणे. Trasaya. Trasaya. Trasayati. Trasayate. नस. नासय नासयति नासयते. इति एते धातवः अत् उपदा धातवः नित्य निजन्ताः. तद्वत् इत उपदा धातवः अस्ति. इत उपदा उत उपदा इति. उदाहरणार्थम् इत उपदा धातोः रूपाणि पश्यामः. राम. तिज् धातु निशातने. कुत्रापि अस्माभिः एतत् दृष्टं. कुत्र दृष्टम्? अस्य धातोः रूपम् अथवा धातोः विषये कुत्रचित् अस्माभिः ज्ञातं. कुत्र? गुप्तिचिकित्भ्यः सन्. स्मर्यते वा? तिज् चिकित्सा. तिज् धातु. तत्र सन् प्रत्ययः चिकित्सायाम् अर्थे चिकित्सति. तिज् तिज् चिकित्सा इति भवति. किन्तु अत्र निशातने टु शार्पन्. भवान् वदतु राम. निजन्तरूपं किम्? तै तै च तै तै. कथं तै? उपदा इक् रस्व इक् उपदा. प्रथम ऐ भवति. रस इक् उपाद. ओ ते तेज तेज गुण गुण सॉरी. यस. तेजय. न तु तैजय. तैजस तु तैजस तु स्वप्नावस्थायां भवति. यदा भवान् स्वप्नावस्थायां प्राप्नोति तत्र भवति. प्रातःकाले. न तु तेजयति तेजयते. तैजस. तैजस जानाति किम्? तेजस तैजस. तैजस किम्? सूक्ष्म व्यष्टि सूक्ष्म शरीर अभिमानी आत्मा तैजसः. सुषुप्ति अवस्थायां भवान् तैजसः एव. स्वप्नावस्थायां सुषुप्ति स्वप्नावस्थायां. करेक्ट. वाचस्पति. Smetaya. स्मेटय.
स्मेर्टयति स्मेर्टयते तद्वत् एते सर्वे इतुपदा धातवः इदानीम् उत्तुपदा राम मुच् धातु मोचय मोचय तेन मोचयति मोचयते वाचस्पति छुट् छेदने चो- चोटय चोटयति चोटयते ऋतुपदा धातु पृथ् राम सरण्जी कथं um, um, how can we know this? All these dhatus are ubepadi. Ni, ni, but निचश्च nichascha प्रायेण nichascha. निजन्त धातवः उभयपदिनः कर्तृभिगामि क्रियापले निचश्च इति सूत्रेण तत्र पश्यतु निचश्च इति सूत्रमस्ति किल तत्र अनुवृत्तिः भवति कर्तृगामिनी क्रियापले स्वरित ङितः कर्तव्यप्राये क्रियापले इति अनुवृत्तिः अस्ति कर्तव्यप्राये क्रियापले निचश्च सूत्रेण आत्मनेपदी भवति शेषात् कर्तव्यपरस्मैपदम् इत्युक्ते परगामी क्रियापले परस्मैपदी भवति अतः एव उभयपदी इति I was thinking this this will follow the original dhatu, not like that. Yes, if not original dhatu. You have to all nijanta. Only, there are some exceptions, certain things that we will see. Pragena generally, most of them will be ubhayapadi. Even if it is atmanepadi dhatu, it will be ubhayapadi. Okay. For nijanta. But there are certain things other we will see. Then rikaranta dhatu, vadatu rama. Prit, rit upada. Dhatu rikaranta. Prit, prakshepe. Parthaya. Katam parthaya. Parthaya. Not parthaya. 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 Not parthaya. Parthayati. Parthayati. Parthayate. Parthayate. Kripu. Vachaspati. कर्पय न तु कर्पय एतद् अस्माभिः दृष्टम् अस्य धातोः रूपं कुत्रचित् दृष्टं कुत्र कृप् धातोः ऋकारस्य लकार आदेश भवति कल्प भवति तेन कल्प कल्पी कल्पे कल्पय तेन रूपं कल्पयति अथवा कल्पयति कृपो रो लः इति सूत्रं दृष्टं वा कृपो रो लः कृप् धातोः तत्र ऋ अस्ति किल यदा तत्र तस्य अर् रेपः भवति तत्र रेपस्य स्थाने लकारः आदेशः भवति कृपोरो लः इति चिन्तयामि द्वादिगणे आत्मनेपदी धातु कल्पते कल्पेते कल्पते ब्रह्मभूयाय कल्पते यं हि न व्यतयन्त्यन्ते पुरुषं पुरुषर्षभ सुख दुःख समं धीरं सोऽमृतत्वाय कल्पते गीतायामपि अस्ति द्वितीयाध्याये पंचदशतम श्लोके कल्पते कृपया पश्यतु तत्सूत्रं नो चेत् पश्यामः अनन्तरं कल्पय कृपोरो लः इति सूत्रेण तत्र रेपस्य स्थाने लकारादेशः भवति कृप् धातोः रेपस्य लकारः भवति ओके इदानीं राम कृत् धातुः तु कृत् एव तस्य रूपं किम् राम this kartaya
कर्तय रस्वैक तत्तु न तु रस्वैक उपदा दीर्घः अस्ति Oh, correct, correct, कथं correct. सार्वधातुकार्धधातुकयोः भवति पुगन्त अथवा पुगन्तलघुपदस्य 7386 कथं भवति न भवति No, Bhavati. किन्तु Not hraswa. So, हम्म, कृतय. कृतय नो सर No. उपदाऋकारस्य किं भवति ऋतः इद्धातोः उपदायाश्च सर्वं विस्मृष्टं विस्मृतं भवान् all forgotten ऋतः 7100 71101 71104 then उदोष्ट्यपूर्वस्य सर्वं पूर्वं दृष्टम् आरम्भे ऋतः इद्धातोः ऋकारान्तधातूनां इर् आदेशः भवति उपदायाश्च सूत्रमस्ति वा उपदायाश्च forgotten Upadayaश्च. so problem Yes. Ikara. ऋत तत्र अतः ऋकारस्य स्थाने इर् आदेशः तेन क्यर्त अनन्तरं किं भवति दीर्घादेश. दीर्घ कथं भवति ऋभोः उपदायाः दीर्घः हलि च उपदायां च इति सूत्रम् अस्ति 8279 forgotten all okay उपदायाश्च इति सूत्रेण ऋकारस्य इर् आदेशः उपदायां च इति सूत्रेण इकः दीर्घः भवति 8 or 79 we have seen you remember all these sutras are in the beginning not now Yes. Vachaspati remember Oh. once upon a time we saw somewhere in the last Kali Yuga I think that you have to apply sir both are upadaya one is upadayascha other one is upadayamcha see the difference one is Yes. 71102 I think other one is 8279 or something okay 78. forgotten so apply that therefore upada dirghatam bhavati tena kirta kirt plus Irta. nich kirti But this Hmm. this E is not Upadaya. It's the antepenultimate. Okay, kru becomes ki, kir, kirt. Repa and takara. Upada only. Upada bhuta repasya upadayaha ikaha dirgha bhavati halipare. When followed, when repa, that is upada, followed by hal and preceded by ik letter, the ik will get dirgha. Remember, right? Yes. Now kirt plus e becomes kirti. And latrupam would be kirti, kirtaya, kirtayati, kirtayate. Simple, right? Nice. Yes. You need to spend some time daily or to read, recall what we have learned. Okay. Oh, yes. Now, Shesha Dhataha, two dhatus we will do. Rama, Vachaspati, Ark. Remaining dhatus. Arkaya. Arkayati. Sir, upada varnaha repaha. Atu akaraha. So, उपदायाः दीर्घः वृद्धिः न भवति अर्की Arki. अर्की एव अर्की अर्के अर्कय अर्कय इति रूपम् अर्कयति अर्कयते now you at least you must spot what is upada you should not say upada is akara you should not look upon we have grown to some level now because ark is given upada is akara you should not say right ark it is repa followed by kakara is a repa is upada there should not be problem in identifying the repa as upada okay
Okay. Be vigilant. Then chak dhatu. Rama. Chak. This also chakaya. Same. Huh? Chakaya. Chakaya. Yes. Chakki, chakke, chakkaya. Chakkayati. Chakkayati. Chakkayate. Chakkayate. Okay. I think this much is enough. We have done a lot of abhyasa. Tatra nitya nijantaha etadapi drishtam. Purvam drishtam kila. Yapadayah mitaha. We have seen some dhatus. Nyapadi gana dhatu. Do we saw the rastas? Have we seen or not? Yes. Remember we saw some dhatus. Nyapadi dhatus. Nyapadi. Yes. Nich pratyaya, please. I will read you. Try, will understand. Nich pratyaya swarte preranate cha dhatoha bhavati. Clear? It comes after dhatu swarte or causative. They preranate. Nanye mito hareto iti ekam ganasutram asti. Ganasutra pate. Ityukte dhatu. These are all my write up. Okay. Just follow whether you just read whether you follow it. Dhatu patantargata ganasutrena. This I copied. Nyapadi व्यतिरिक्ताः धातवः अहेतुमन्नौ संधि अहेतुमत् नौ परे निच परे मितः न भवन्ति. What does it mean? From the dhatu pata only I have written. I have not done anything. Na anye, other. Na mitaha, mit dhatus will, other will not be mit, which are ahetau. The ahetu means hetu, na hetu, ahetu, which are not ahetu. Means what? Okay. The meaning I have written. Ityukte, nyapadi dhataha sarve swarte. When swarte now pratyaya comes after the dhatu, then mitaha bhavanti. Swarte nyapadi dhatus, those 5 or 6 dhatus, nich pratyaya, when swarte is added to those dhatus, then they will enjoy the sanya mit sanya. Other dhatus in the nyapadi vyatirittaha dhatavaha ahetumat, not in hetu. It means swarte mitaha na bhavanti. They will not enjoy the sanya mit sanya. That is churadigana dhatus. Other than nyapadi dhatus, swarte nich, when nich pratyaya, when it is added to the dhatu, they will not be mit. So it means only those dhatus which I have listed here, nyapadi dhatavaha te sham nama eva mit bhavati, mit sanya bhavati. Mit sanyaya kim prayojanam mitam rasvaha iti sutrena. The sutra where it is 6492 sutra patantargata sutra, which is sutra pata. Tena punaha rasvaha bhavati. Dirghadesham krutva atopadayah punaha rasvadeshaha bhavati. Please see nyap plus nich by 7 to 115. Nyap will become nyap, and then since this dhatu enjoys a sanya mit, because nich pratyaya is swarte added to the dhatu, nyapadayah mitaha, nyapadi dhatu, and therefore enjoys mit sanya, therefore it will become rasva. Rasva means the vowel in the dhatu becomes shortened. Only one vowel is that nya, a, that will become rasva. So nya plus e, nyapi. Then when we add pratyaya, nyapi, nyape, nyapaya, nyapayati iti rupam. Understand? Yes. Yes. So those dhatus are what dhatus? Which we have seen. These 6 dhatus. Yeah. In the dhatu pata. Now you take dhatu pata. Keep dhatu pata by your side. It's important. So please see what I told last class, the same thing, and I'm going to say something more. So interesting and little confusing maybe also. If time is there today, I will do
or half of them I will tell next class. So you can see here, Nyapadaya, those dhatus which we saw in the last class, Nyapadaya, these are the, I highlighted like this. Nyapaha, Micha, these dhatus. Ganasutram is Nanye mito heto. Anye dhatavaha ahetau, not in the sense of hetu, that is swarte, mitaha na bhavanti, other dhatus. Iti Ganasutram is that. So it means only these dhatus, 6 dhatus only enjoy the sanya mit. Okay, therefore it becomes rasva. Understand? Yes. Okay. Now I will show here this, and then I will explain something more. Please see the. It's Hmm. Charanjit, just one question. This it says that this Hraswa Adesha comes not in a hetu, meaning only for Churadikana. Not rasva desha, sir. Mit sanya. Mitsanya. Oh, Mitsanya. Not rasva desha. Mit sanya. Because it enjoys mit sanya, ataha eva mitam rasvaha sutrena rasvaha bhavati. Assigning the dhatus mit sanya, and by the sutra mitam rasvaha, we make it rasva. Because by nich it becomes dirgha, you bring it back to rasva by mitam rasvaha. Not for all the dhatus, only the dhatus nyapadayaha, which takes swarte nich, important. Swarte nich. If it is praranarte, then it is not mit. Understand? Not mit. Yes. That's what I have written very this clearly. Na and na nye meaning not other dhatus. Only this. Yes, only these dhatus. Okay. Dhatu patantargata ganasutrena nyapadi vyatirittaha dhatu. Anye means other dhatus. Ahetumannau. Ahetumat means not in the causative, that is swarte mitaha na bhavanti. Ityukte, the meaning is these 6 dhatus alone, swarte, when it takes swarte nich, then they will enjoy the sanya mit. If swarte nich is not added, praranarte, then it will not be mit. It will be nyapayati, form will be, not nyapayati. Understand? Similarly, Yes, yamayati, chagayati, like that form will become. Okay. Yes, because this is there are four negations. Yeah. Four negations. Yes, that is na very. Anye Yatirikta Ahetu and then yes, na Bhavanti. Yes, Ahetu, then yes, right. Ahetu also is there. Yes. 3 negations are there anyway. Now, Churadikana, you see, 10th Gana. How many dhatus are there? Around 300 and something is there. 330 dhatus. Let us keep like that. Okay. So now, first dhatu is Chur dhatu. Okay. Up to starting from Chur dhatu, then Ata Churadayaha, up to up to 119. What is the 119? Stupa Samuchraye. So these dhatus are there, right? So starting from Chur dhatu up to this dhatu, okay. I will tell, and then the reason I will tell in the next class, because I don't have time to explain that now. Reason. I just tell, I can just understand. Just hear and understand. It is okay. That much is enough. Okay, 1 minute. Samachraye.
And after 119, what is the next dhatu? Akusmadadmane padinaha. Okay. No, sorry. Chitasan. Akusmad atmane padinaha, 120. This is dhatu? Not dhatu. Oh. So by this, it means up to 1119, please see. Starting from chur dhatu, up to the dhatu 119, they are parasmai padi dhatus. Parasmai padinaha. Okay. Then akusmat atmane padinaha. Up to kus, that is a dhatu. That is a dhatu. Akusma, that is not kusma dhatu is a kusman nova and the up to here. Kusman means it tells you up to where. Kusmanam nova 155. Kusma namnaha kusma pratipadikat. Kusma is the pratipadikam. So that this dhatu charadigana has got one pratipadikam also. That also will take nichpratya tena kusmayate iti rupam. Kusmayate iti rupam. Yes. Dhatu will take nichpratya. Dhatu pratipadikam. Kusma is a pratipadikam. In the dhatu pata we have a pratipadikam. Okay. Okay. That's why charadigana little little, I won't say complicated, little complicated. Okay, can say. So dhatu pata has got kusma pratipadika and that will take nishprataya optionally. Therefore, rupam kusmayate, kusmayete, kusmayante. Now, from 120 up to 155, the dhatu pata. You can hear and you can write it later also, or I will write and do later. From first dhatu to 119, it is parasmai padi. 120 to Akusmat Atmane Padinaha means all these dhatus are Atmane Padinaha. Ete dhatavaha Atmane Padinaha. You follow? These dhatus are Atmane Padinaha. These dhatus we can call by the name Akusmiyaha. Akusmiyaha Atmane Padinaha. These dhatus are Atmane Padidhatus. Okay. Then 156. Starting from 156 up to 200. Okay. 156 up to 200. Again, these dhatus are, these dhatus, in fact, the 156 to 200. If you see 156, 200, in my document here, that is what I have covered. That's a Sheshe Dhataha, if you see. 156 to 200. Where is that? Okay, it's gone. In my file here. Yes. In this file I have covered Shesha Dhataha, what we read now. So other dhatus, all those dhatus are covered here. 156 to 200 in the table. Anyway, that we will see later. So 156 up to 200. Where is 200? 1 minute. 156. From 156, yeah. Charcha Adhyayane iti Arabhya. From this sutra onwards, up to that sutra, up to the dhatu, 200th dhatu. 200th dhatu is Adrishadva. That is Shwad Aswadane. Okay, up to this dhatu and Shwad Aswadane. So 156 to 159, those dhatus, these dhatus are Nitya Nijanta Dhatavaha. These dhatus 156 to 200 will take Nich Pratyaya
compulsorily. Just to note this, all this. First I said, from the first dhatu up to all, see, I'm going to say two things here, please. That is number one, dhatus taking nich pratyaya, which is mandatory, and vikalpa, optional. That's one thing. Next thing is dhatus which are parasmepadi and atmanepadi. Those dhatus. Some dhatus can be both. Some dhatus which are given parasmepadi, atmanepadi. So those points I'm saying, that's what I'm saying. I'm going to say further in the next class also. So starting from the first dhatu, please see, again I'm saying, starting from the first dhatu, chur dhatu onwards, up to the dhatu, the 119, these are parasmaipadi dhatus. You can remember like that. And we will talk about on this in detail later, up to 119. From 122 up to 122, 155. 155. Up to 155 is kusma. These are atmanepadi dhatus. From 156 up to 200. 156 up to 200. These are nitya nijanta dhatavaha. These dhatus will take nich pratyaya mandatorily. Okay. And in this, within this dhatu, we have one more Gana Sutra, Aswadaha Sakarmakat. We will discuss that in the next class. What is that? It is. That is about Atmanepadi and Parasmepadi. Okay. Then, from the Adrishadva, starting from here, up to Drishad, that is starting from 200, up to Drishad. Drishad, where is that? I have highlighted. So easy to identify. Drisha Sahane, from 200 to 241, the dhatus will take nich pratyaya optionally. So, from 200 to 241, any dhatu you take. For example, yuji dhatu is there. Yuji dhatu you will have U becomes O, yoji, yojayati is one form. Other form is yojati, also you can say. Not having nich, yuj plus shap plus tip. You understand? Optional nich. Here I have pencil I have written. Vaikalpika nich pratyaya is optional. Even though in this Gana, 200 to 41. Then 242 onwards, all these Adanta dhatus start. This is only conjugation where we have dhatus ending with akara, not ita letter. Katha is a dhatu is kata, a and to a ka, that a is there, tha and a is there. There is no ita letter. Katha is a dhatu. Adantaha, 242 to the last dhatu of this conjugation, 332. 332 is the last dhatu. All these are Adanta Dhatavaha Kata dhatu. So Kata plus nature, then what will happen? That is where we are going to see some special sutra. Stanivat Adeshaha Anal Vidau Achaf Paraspin Purva Vidau. Sutra is there that comes in this context. Stanivat Adeshaha. That we will see later. This. Okay, this is just a quick, not overview, quick overview. In detail, we will see the next class. Okay, some dhatus will take Atmanepadi, some will take Parasmepadi, and some dhatus will take mandatory nich, some will take Vaikalpika nich. So those we are going to see. After that, we will get into the sutras and the rupams of the dhatu, rupani. Okay. We'll stop here. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate Om Shanti Shanti Shanti
हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. You want this dhatu pata because I have marked here yellow, yellow and all, so it'll be easy for you to track. Yes, please. If you want, Very I can nice. send this. For Yes, 10th we can. conjugation, you can use. Okay. At least धन्यवादः. Yes. धन्यवादः.